नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भाजपा दल नेतृत्वे समूल परिवर्तनं प्रख्याप्य केंद्र भाजपा दल संघः नवमुखान् मुख्यधारा राष्ट्रीयाद् विमुखान् च अभिभाव्य एव नूतन निर्णयः केंद्र भाजपा संघः करोति स्म। 24-द्विसहस्रतमे निर्वाचने स्थानभ्रष्टा भूतपूर्व मंत्रिणी श्रीमती स्मृति ईरानी देशीय मुख्य कार्यदर्शी पदम आरूढ़वती अस्ति। केंद्र वाणिज्य मंत्री श्री पीयूष गोयल महोदयः भाजपा दलस्य वित्तपालकस्थाने आरोहति च। पुनः संघटनायाः परम् आसन्नभाविनि मन्त्रिसभायां परिवर्तनानि च भविष्यन्ति। कैरल्यां श्री के सुरेन्द्रन श्री अनिल आंटनी महोदयौ च देशीय कार्यदर्शी पदवी लभ्यते स्म। आरएसएस निर्वाहक समिति अंगम श्री राम माधव महोदयः उपाध्यक्ष स्थाने श्री पीएल संतोष महोदयः संघटना उत्तरदायित्व मुख्य कार्यदर्शित्व स्थाने च आरूढ़वन्तौ स्तः। झारखंड राज्ये अपि कॉकरोच जनता पार्टी अथवा सीजेपी संघेन कृत विद्यार्थी प्रक्षोभणानि विजयपथं प्राप्तानि सन्ति। झारखंड राज्ये परीक्षायां संजाते क्रमराहित्ये प्रश्नपत्रिका विवादस्य च पश्चात्तरे एव सीजेपी नेतृत्वे छात्राः प्रक्षोभणानि कृतवन्तः आसन्। आगस्कारिणः प्रति कर्शन निर्णयः करिष्यति इति झारखंड मुख्यमंत्री श्री हेमंत सोरेन प्रख्यापयति स्म। सर्वापि परीक्षाः तद्वारा वृत्तिम् आरूढाः नियमनानि च स्थगितव्याः इति द्रुतकालमन्त्रिसभा समारोहे सः प्रास्थौत्। 14-द्विसहस्रोत्तमवर्षात् प्रभृति कृतपरीक्षाः सर्वेपि परिशोधनाः भविष्यति। वरिष्ठविरतः IAS कर्मकरस्य श्री अमिताभ कौशिक महोदयस्य नेतृत्वे नूतन संघस्य कार्यनिर्णयः करिष्यति इति श्री हेमंत सोरेन महोदयः प्रस्तौति स्म। धन्यवादः।